श्री परमात्मने नमः। ओम श्री परमात्मने नमः। अथ नवमोऽध्यायः। अथ नवमोऽध्यायः। श्रीभगवानुवाच। श्रीभगवानुवाच। इदं तु ते गुह्यतमम्। इदं तु ते गुह्यतमम्। प्रवक्ष्याम्यनसूयवे। प्रवक्ष्याम्यनसूयवे। ज्ञानं विज्ञानसहितं। ज्ञानं विज्ञानसहितं। यज्ञात्वा मोक्षसे शुभाः। यज्ञात्वा मोक्षसे शुभाः। राजविद्या राजगुह्यम्। राजविद्या राजगुह्यम्। पवित्रमिदमुत्तमम्। पवित्रमिदमुत्तमम्। प्रत्यक्षावगमम् धर्म्यम्। प्रत्यक्षावगमम् धर्म्यम्। सुसुखं कर्तुमव्ययम्। सुसुखं कर्तुमव्ययम्। अश्रद्धधाना पुरुषा। अश्रद्धधाना पुरुषा। धर्मशास्य परन्तप। धर्मशास्य परन्तप। अप्राप्य मां निवर्तन्ते। अप्राप्य मां निवर्तन्ते। मृत्युसंसारवर्त्मनि। मृत्युसंसारवर्त्मनि। मया ततमिदं सर्वम्। मया तदमिदं सर्वं जगदव्यक्तमूर्तिना। जगदव्यक्तमूर्तिना। मत्स्थानि सर्वभूतानि। मत्स्थानि सर्वभूतानि। न चाहं तेष्वस्थितः। न चाहं तेष्वस्थितः। न च मत्स्थानि भूतानि। न च मत्स्थानि भूतानि। पश्य मे योगमैश्वरम्। पश्य मे योगमैश्वरम्। भूतभृन्न च भूतस्थो। भूतभृन्न च भूतस्थो। ममात्मा भूतभावनः। ममात्मा भूतभावनः। यथाकाशस्थितो नित्यम्। यथाकाशस्थितो नित्यम्। वायुः सर्वत्र गो महान्। वायुः सर्वत्र गो महान्। तथा सर्वाणि भूतानि। तथा सर्वाणि भूतानि। मत्स्थानीत्युपधारय। मत्स्थानि तूपधारय। सर्वभूतानि कौन्तेय। सर्वभूतानि कौन्तेय। प्रकृतिं यान्ति मामिकाम्। प्रकृतिं यान्ति मामिकम्। कल्पक्षये पुनस्तानि। कल्पक्षये पुनस्तानि। कल्पादो विसृजाम्यहम्। कल्पादो विसृजाम्यहम्। प्रकृतिं स्वामवष्टभ्य। प्रकृतिं स्वामवष्टभ्य। विसृजामि पुनः पुनः। विसृजामि पुनः पुनः। भूतग्राममिमं कृत्स्न। भूतग्राममम कृष्ण। वशं प्रकृतेर्वशात्। वशं प्रकृतेर्वशात्। न च मां तानि कर्माणि। न च मां तानि कर्माणि। निबध्नन्ति धनञ्जय। निबध्नन्ति धनञ्जय। उदासीनवदासीन। उदासीनवदासीन। असक्तं तेषु कर्मसु। असक्तं तेषु कर्मसु। मयाध्यक्षेण प्रकृतिस्तु। मयाध्यक्षेन प्रकृतिः सूयते सचराचरम्। सूयते सचराचरम्। हेतुनानेन कौन्तेय। हेतुनानेन कौन्तेय। जगद्विपरिवर्तते। जगद्विपरिवर्तते। अवजानन्ति मां मूढा। अवजानन्ति मां मूढा। मानुषीं तनुमाश्रितम्। मानुषं तनुमाश्रितम्। परं भावमजानन्तो। परं धावमजानन्तो। मम भूतमहेश्वरम्। मम भूतमहेश्वरम्। मोघाशामोघकर्माणो। मोघाशामोघकर्माणो। भोगज्ञानाविचेतसः। भोगज्ञानाविचेतसः। राक्षसीमासुरीं चैव। राक्षसीमासुरीं चैव। प्रकृतिं मोहिनीं श्रितः। प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां पार्थ। महात्मानस्तु मां पार्थ। दैवीं प्रकृतिमाश्रितः। दैवीं प्रकृतिमाश्रिताः। भजन्त्यनन्यमनसो। भजन्तनन्यमनसो। ज्ञात्वा भूतादिमव्ययम्। ज्ञात्वा भूतादिमव्ययम्। सततं कीर्तयन्तो माम्। सततं कीर्तयन्तो मां। यतन्तश्च दृढव्रतः। यतन्तश्च दृढव्रताः। नमस्यन्तो
नमस्यन्तश्च मां भक्त्या नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते यजन्तो मापुपासते एकत्वेन पृथक्त्वेन एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञस् अहं क्रतुरहं यज्ञस् स्वदाहमहमौषधम् स्वदाहमहमौषधम् मन्त्रोऽहमहमेवाज्य मन्त्रोऽहमहमेवाज्य महमग्निरहं हुतम् महमग्निरहं हुतम् पिताहमस्य जगतो पिताहमस्य जगतो माता दाता पितामहः माता दाता पितामहम् वेद्यं पवित्रमोङ्कार वेद्यं पवित्रमोङ्कार रुक्सामयजुरेव च रुक्षाम यजुरेव च गतिर्भर्ता प्रभुः साक्षी गतिर्भर्ता प्रभुः साक्षी निवासशरणं सुहृत् निवासं शरणं सुरत् प्रभव प्रलयस्थानं प्रभव प्रलयस्थानं निदानं बीजमव्ययम् निधानं बीजमव्ययम् तपाम्यहमहं वर्षम् तपाम्यहमहं वर्षम् निगृह्णामित्सृजामि च निगृह्णामुत्सामि अमृतं चैव मृत्युश्च अमृतं चैव मृत्युश्च सदसच्चाहमर्जुन सदसच्चाहमर्जुन त्रये विद्या मां सोमपापूतपापा त्रैविद्या मां सोमपापूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते यज्ञैरिष्ट्वा स्वर्गलोकम् ते पुण्यमासाद्य सुरेन्द्रलोक पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति मश्नन्ति दिव्यान् दिवि देव भोगान् मश्नन्ति दिव्यान् दिवि देव भोगान् ते तं भुक्त्वा स्वर्गलोकं विशालम् ते तं भुक्त्वा स्वर्गलोकं विशालम् क्षीणे पुण्ये मर्त्यलोकं विशन्ति क्षीणे पुण्ये मर्त्यलोकं विशन्ते एवं त्रयी धर्ममनुप्रपन्ना एवं त्रयी धर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो माम् अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते ये जनाः पर्युपासते तेषां नित्याभियुक्तानां तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् योगक्षेमं वहाम्यहम् येऽप्यन्यदेवता भक्ता येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम् यजन्त्यविधिपूर्वकम् अहं हि सर्वयज्ञानाम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च भोक्ता च प्रभुरेव च न तु मामभिजानन्ति न तु मामभिजानन्ति तत्त्वेनातश्च वन्ति ते तत्त्वेनान्तश्च वन्ति ते यान्ति देवव्रता देवा यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रतः पितॄन् यान्ति पितृव्रता भूतानि यान्ति भूतेज्या भूतानि यान्ति भूतेज्य यान्ति मद्याजिनोऽपि माम् यान्ति मद्याजिनोमि माम् पत्रं पुष्पं फलं तोयम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति यो मे भक्त्या प्रयच्छति तदहं भक्त्युपरुत तदहं भक्त्युपहृत मश्नामि प्रयतात्मनः मश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यत्करोषि यदश्नासि यज्जोषि ददासि यज्जोषि ददासि यत् यत्
यत्तपस्यसि कौन्तेय यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवम् शुभफलैरेवम् मोक्षसे कर्मबन्धनैः मोक्षसे कर्मबन्धने सन्न्यासयोगयुक्तात्मा संन्यासयोगयुक्तात्मा मुक्तो मामुपैष्यसि मुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु समोऽहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रियः न मयि न प्रियः ये भजन्ति तु मां भक्त्या ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् मयि ते तेषु चाप्यहम् अपि चेत्सु दुराचारो अभितेत्सु दुराचारो भजते मामनन्यभाक् भजते मामनन्यभाक् साधुरेव समन्तव्यः साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सः सम्यग् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा क्षिप्रं भवति धर्मात्मा शाश्वच्छान्तिं निगच्छति स्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति न मे भक्तः प्रणश्यति मां हि पार्थव्यपाश्रित्य मामि पार्थयपाश्रित्य येऽपि स्युः पापयोनयः येऽपिषु पापयोनयः स्त्रियो वैश्यास्तथा शूद्राः स्त्रियो वैश्यास्तथा शूद्राः येऽपि यान्ति परां गतिम् तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मणाः पुण्या पुनर्ब्राह्मणा पुण्या भक्ता राजर्षयस्तथा भक्ता राजर्षयस्तथा अनित्यमसुखं लोक अनित्यमसुखं लोक इमं प्राप्य भजस्व माम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मध्यायि मां नमस्कुरु मामे वैश्यसि युक्त्वैव मामे वैश्यसि युक्तैव आत्मानं मत्परायणः आत्मानं मत्परायणः आत्मानं मत्परायणः आत्मानं मत्परायणः ॐ तत्सदिति ॐ तत्सदिति श्रीमद्भगवद्गीतासु श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां ब्रह्मविद्यायां योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः नाम नवमोऽध्यायः।